श्री विष्णु सहस्रनाम स्तोत्रम्। ओम श्री परमात्मने नमः। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्य पारिषद्याः परः सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रविष्णवे। नमः समस्तभूतानां मादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। त्वमेव चारयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमश्चस्य यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेत् चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवः स्थाणुर्
भूतादिनिधिरव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः उशराक्षो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हर्षिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टास्तविरो ध्रुवः ग्राह्य शाश्वतः कृष्णो लोहिताक्षा प्रदर्दनः प्रभूतस्त्रिकबुद्धाम पवित्रं मंगलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः सरलं सर्व विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा विशाकृतिः रुद्रो बहुशिरा वहुर्विश्वयोनिः शुचिस्रवा अमृतः श्वासतस्थाणुर्वरारोहो महातपाः स्वर्गः शरविद्भानुर्विक्षक्षेणो जनार्दनः वेदो विद्विद्व्यङ्गो वेदांगो वेदवित्कविः लोकाधक्षासुराधक्षो धर्माधक्षा कृताकृतः चतुरात्मा चतुर्व्यूः चतुर्दृष्टा चतुर्भुजः भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु रमोघः शुचिरुर्जितः अतीन्द्रियः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्या सदा योगी वीरः माधवो मधुः अतीन्द्रियो महास्मायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिदृश्यवपुः श्रीमान् मेयात्मा महादधृक् महीश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः संधाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसहस्रग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः आहा संवर्तको वह्नि रनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधिक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहन्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशेषकिच्छुषिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विश्वपर्वा विशूदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकद्रूपो बृहद्रूपा शिविष्टा प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः समष्टाक्षरो मंत्रश्चंद्रान् सुभास्करान् द्युतिः अमृतां सुदभो भानुः ससबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मा पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः
कामः कामप्रदः प्रभु युगादिकृद्युगावर्तो नैकमायो महासनः अदृशो व्यक्तरूपस्य सहस्रजित् अनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राण प्राणदो वासवानुजः अपां निधिर्धिष्ठान प्रमत्तः प्रतिष्ठितः स्कंदा स्कंदरो धूर्यो वरदो वायुवाहन वासुदेव बृहद्भानुर्रादिदेवो पुरंदरः अशोकस्तारणहस्तारः शूरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरिद्धो वृद्धात्मा मौक्षो गरुडध्वजः अतुलः सर्वो भीमः संयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितिर्मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवः शोभणादेवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवस्यायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परद्धिः परमस्पष्टस्तुष्टः पुष्टः सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयोन्नयः वीरः सत्यमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकेशो महाभोगो महाधनः अनिर्वृष्णः सविष्णु भूर्धर्मयुपो महानखः नक्षत्र नेमिर्नक्षत्री समः श्यामः समीहनः यज्ञयज्ञो महाजस्य क्रतुः सत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुब्रतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरो जितिक्रोधो वीरवाहुर्विदारणः स्वापनः स्वपसो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्तधर्मकृद्धर्मी सदसत्सर्वमक्षराम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तनेमिः सस्वस्थः सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरजित्पुरुषोत्तमः विनियोजया सत्यसन्धु दासार्ह शाश्वतां पतिः जीवो विनियता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा मधु दधिशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशादक्षो महाशृङ्गः कृतान्कृत् महावराहो गोविन्दः सुषेणः कर्णाङ्गदिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्यः सहस्रणगतिसत्तमः सुन्धवाखण्डपरशुर्दारिणो द्रविणप्रदः दिवस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषसं भिषात्
संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणां शुभांगा शान्तिदः स्वस्था कुमुदः कुबलेशयः गोहितिर्गोपतिर्गोप्त्वा वृक्षभाक्षो विषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांबरः श्रीधः श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिछिन्न संशयः उदीर्णः सर्वतच्चक्षुरनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भ विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमी निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशया हरिः कामदेवा कामपाला कामी कान्ताकृतागमः अनिदृश्य वपुः विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तवः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यता पुण्य पुण्यकृतिरनामया मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदि श्रेष्ठो सन्निवासासुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः एको नैकः स्तवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो धृता शीर्षलश्चलः आमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सप्तमेधाधराधरः तेजो वृषोद्धृतिधरः सर्वशस्त्रभिताम्बरः व्यग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुन्दो रत्नलाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तु महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः रजन्यः पावनो नीलः अमृताशो मृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुचि शत्रुतापनः न्यग्रो दोदुम्बरो वस्थश्चाणुरान्ध्रिनिषूदनः सहस्रार्ची सप्तजिह्वा सप्तैधा सप्तवाहना अमूर्तिरनघोचिन्त्यो भयकृत् भयनाशनः अणुबृहत्कृशः स्थूलो गुणभिर्निगणो महान् अधृतः स्वधृतः स्वास्यः प्राङ्वंशो वंशवर्धना भारभृत्कथितो योगी योगीशा सर्वकामदा आश्रमः श्रमणः सामः
सुवर्णो वायुवाहन धनुर्धरो धनुर्वेदो दंडो दमयता दमः अप्राजिता सर्वसहो नियंता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हुर्हः प्रियकृत् प्रीतिवर्धना विहाय सद्गतिर्ज्योतिः सुरुचिर्हुतभुक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनंतो हुद्भुग्भोक्ता सुखदो नैकजोग्रजः अनिवृष्णा सदामर्षि लोकधिष्ठानमद्भुतः सनातनतमः कपिला कविरव्यय स्वस्तिदः स्वस्कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रिः कुण्डली चक्री विक्रम्यूर्जित शासना सप्तादिगः सप्तशः शिशिरा सर्वरीकरः अक्रूरापेशलो दक्षो दक्षिणः समिताम्बरः वितत्तमो वीतभयः पुण्यश्रवणकीर्तना उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशना वीरः रक्षणा सन्तो जीवनः परिवस्थिता अनन्तरूपो अनन्ता श्रीर्जितमन्युर्भयापः चतुरस्रो गवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वा सत्पथाचारः प्राणदः प्रणवप्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारा सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधना यज्ञान्तकृत् यज्ञगुह्य मन्नोन्नाद इव च आत्मयोनि स्वयं जातो वैखानः सामगायन देवकी नंदन स्वष्टा सितिसः पापनाशना शंखभृन्दकी चक्री सारंग धन्वा गदाधरा रथांगपाणि रक्षोभ्यः सरप्रहरणायुधः ओम इतीदं कीर्तनीयस्य केशवस्य महात्मना नाम्ना सहस्रं दिव्यानां मशेषेण प्रकीर्तितां यैदं शृणुया नित्यं यस्यापि प्रकीर्तयेत् मा शुभं प्राप्नुयात् किंचित् सोमुन्नेः च मानवा वेदांगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः साक्षूद्रा सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी चात्रमाप्नुयात् कामानमाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्या सदुत्थाय श्रुतिस्तद्गतमानसा सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशा प्राप्नोति विपुलं ग्रातिप्राधान्यमेव च अचलां श्रियमवाप्नोति श्रेयः प्राप्नोत्यमनुत्तमं न भयं कचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येद बन्धनात् भयान् मुच्येद भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतिरत्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यु वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विस्मृते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते एवं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखशान्तिर्श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः चन्द्रार्क नक्षत्रा खं दिशो भूर्महो दधिः
वासुदेवस्य वीर्येण विरजितानि महात्मना ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशी वर्तेदं कृष्णस्य च चराचरम् इंद्राणी मनोबुद्धि सत्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युत ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदा शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनम् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः स्त्रीलोकान् व्याप्त भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः सेह प्राप्तं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्त ये पुष्यराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम्। ओम नमः